वीणाधरे विपुलमङ्गलदानशीले भक्तार्तिनाशिनि विरिञ्चि हरीशवन्द्ये कीर्तिप्रदेखिलमनोरथदे महार्हे विद्याप्रदायिनि सरस्वति नौमि नित्यम् वंशी विभूषितकरान्नवनीरदाभात् पीताम्बरादरुणबिम्बफलादरोष्टात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने कृष्णात् परं किमपि तत्त्वमहं न जाने। परमसम्मान्याः साहित्यशास्त्रप्रवीणाः संस्कृतानुरागिणः विद्वांसः काव्यरसलोलुपाः भ्रमराः सुकवयः अद्य उत्तराखंड संस्कृत अकादमी द्वारा काव्यलक्षण विषये स्वकीयं वक्तव्यं प्रस्तोतुम् अहम् आमन्त्रितोऽस्मि। यथामति अहं स्वकीयं वाक्यमेव समुपस्थापयामि। विद्वद्भ्यः यदि रोचते तर्हि आत्मानं धन्यं मनसे। तत्रादौ वायुनन्दन पाण्डेयं वन्देऽहं शास्त्रविग्रहं पादाम्बुजरजो यस्य काव्यलोकेऽवलोक्यते। मान्याः, एतद्धि काव्यं किं रूपम् अर्थात किमिदं किं स्वरूपमिति विषये आभरतमुने अभिराजपर्यन्तमनेक आचार्यास्तदनुगामिनश्चान्ये वा स्वतन्त्राः समीक्षकाः लेखकाः काव्यशास्त्रीयतत्त्वानां परिभाषा प्रदानाय उद्विग्नाः काव्यालोचन निपुणचणाः प्राचामालोके वा बहुधा स्वमतम् अलिखन्। अनेकेषां तु मतं प्राचां मतानुसारी, किन्तु बहूनां मतं तु प्राचां मतविपरीतमित्यपि दृश्यते। यन्न रोचते प्रेक्षावद्भ्यः इति आधुनिक काव्यतत्त्वविमर्शकाले प्राचामपि काव्यतत्त्वानि नामशो विलोक्यन्तां तथैव दृष्टिपातेन विषयावगमो हृदयं प्रवेक्ष्यतीति प्रतिजाने। सुहृदः, सर्वप्रथममिदम् अवधेयं किं काव्यमिति। कवेरिदं यञ् कृते काव्यमिति शब्दो निष्पद्यते। कवेः कर्म इति काव्यम्। सामान्यतया उच्यते कवेः कर्म काव्यमिति भवति। तत् काव्यं कीदृशमिति जिज्ञासायां प्रोच्यते। आदिमहाकविना वाल्मीकिनैव काव्यलक्षणं प्रदत्तं वर्तते, किन्तु अत्र बहूनामपि विदुषां ध्यानं गतमेव नास्ति। अनेकेषां गतं स्यादिति अहं नैव तत् वक्तुं कामये, किन्तु पश्यन्तु भवन्तः, आदिकविना महाकविना वाल्मीकिना किं काव्यलक्षणं प्रदत्तम्। उदारवृत्तार्थपदैर्मनोरमैस्तदास्य रामस्य चकार कीर्तिमान् समाक्षरैः श्लोकशतैर्यशस्विनो यशस्करं काव्यमुदारदर्शनः। कश्चिदपि विज्ञजनः विज्ञातुं शक्नोति यत् काव्यलक्षणम् अत्रैव बीजरूपेण सन्निहितं वर्तते। अत्रैव तेन महाकविना किमपि अन्यदपि प्रोक्तमस्ति, तदपि अस्माभिः श्रोतव्यमेव। तदुपगमसमाससन्धियोगं
सममधुरोपनार्थवाक्यवणितं दशशिरसश्च वधं निशामयमुध्वम्। एतदि वाल्मीकि रामायणे बालकाण्डे तृतीय अध्यायस्य मन्ये तत्र 42-43 पद्ययोः वर्तते इति अवश्यमेव अस्माभिः द्रष्टव्यमस्ति। आचार्य भरतेन काव्यस्य न किमपि विशिष्टं लक्षणम् उपात्तमिति, परन्तु यदुक्तं तेन काव्यस्य लक्षणं बहुभिर्निर्मितं तद् एतदेव वर्तते। मृदुललितपदाढ्यं गूढशब्दार्थहीनं जनपदसुखबोध्यं युक्तिमन्नृत्ययोज्यं बहुरसकृतमार्गं सन्धिसन्धानयुक्तं स भवति शुभकाव्यं नाटकं प्रेक्षकाणाम्। अस्माकं कविकुलगुरुः कालिदासः अपि मङ्गलाचरणे एव तत्र काव्यस्य लक्षणं वक्तुमीहत इति अस्माभिः अनुमातुं शक्यते। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अनेके आचार्या वदन्ति शब्दार्थौ काव्यं, किन्तु अस्माकं महाकविः कालिदासः वदति वागर्थौ काव्यम्। एतदेव मूलरूपेण अस्माभिः अवधेयमस्ति। मया तु अभिज्ञानशाकुन्तले शकुन्तलाविषये यद्धि पद्यम् अवलोकितं वर्तते तदेव पद्यं मन्ये कदाचित् काव्यलक्षणतया यथा दृष्टिः तथा सृष्टिः इत्यनेन प्रकारेण तत्र मन्यते। तत् कदाचित् शृण्वन्तु भवन्तः। सरसिजमनुबिद्धं शैवलेनापि रम्यं मलिनमपि हिमांशुं लक्ष्मलक्ष्मीं तनोति इयमधिगमनोज्ञावल्कलेनापि तन्वी किमिव हि मधुराणां मण्डनं न कृतीनाम्। शकुन्तला व्याजेनैव मन्मतानुसारं तु एतत् काव्यलक्षणमेव वर्तते। काव्यम् अलङ्कारसापेक्षं सर्वदैव न भवति इति शकुन्तलाव्याजेन महाकविना प्रतिपादितं वर्तते। अनन्तरम् अस्माकम् आचार्याः आयान्ति भामहाः। एतैः प्रोक्तं शब्दार्थो काव्यमिति। गद्यं पद्यम् इत्यनेन प्रकारेण भेदद्वयं तैः स्वीकृतं वर्तते। शब्दार्थौ सहितौ काव्यं गद्यं पद्यं च तद्विधा। एतस्य कवेः अनन्तरं दण्डिनः क्रमः आयाति। तैः शरीरं काव्यानाम् अलङ्काराश्च दर्शिता, शरीरं तावदिष्टार्थं व्यवच्छिन्ना पदावली। अनन्तरं वामनो तैः प्रोक्तं यत् रीतिरात्मा तु काव्यस्य। आनन्दवर्धनाचार्येण तु ध्वनिसम्प्रदायस्य संस्थापनां कुर्वता प्रोक्तं काव्यस्यात्मा ध्वनिरिति बोधय्यः समाम्नात पूर्वः तस्याभावं जगदुरपरि भाक्तमाहुस्तमन्ये केचिद्वाचां स्थितिमविषये तत्त्वमूचुस्तदीयं तेन ब्रोमः सहृदयमनः प्रीतये तत्स्वरूपम्। अनन्तरम् अनेके आचार्याः येषां काव्यलक्षणम् अस्माभिः प्राप्यते। तत्र राजशेखरः शब्दार्थौ ते शरीरम् अनेनैव प्रकारेण वक्रोक्तिकारः शब्दार्थौ सहितौ वक्र कविव्यापारशालिनी बन्धेभ्यो स्थितौ काव्यं तद्विदाह्लादकारिणी। अत्र आह्लाद इति पदमेव मन्ये काव्यस्य मुख्यं तत्त्वम् इति स्थिरीभवति। अवचित्य विचारचर्चायाम् आचार्यः क्षेमेन्द्रः बहु सुन्दरं प्रोक्तमस्ति। औचित्यं रससिद्धस्य स्थिरं काव्यस्य जीवितं। तयुक्तम् अलङ्कारास्त्वलङ्काराः गुणा एव गुणाः सदा औचित्यं रससिद्धस्य स्थिरं काव्यस्य जीवितम्।
अनन्तरम् आचार्यो मम्मटः साधुकाव्यलक्षणम् उपस्थापयति। समन्वयवादी असौ आचार्यः, यस्य मतं सर्वैरपि प्रायः अभिनन्दितं वर्तते। अनेन तददोषौ आचार्याणां काव्यलक्षणं वच्मि। औचित्यविचारचर्चायाः अनन्तरम् आचार्य मम्मटस्य अत्यन्तमेव सुन्दरं काव्यलक्षणं प्रतिभाति। तद्धि काव्यप्रकाशे तददोषौ शब्दार्थौ सगुणावनलङ्कृति पुनः क्वापि। एतद्धि लक्षणं प्रायशः सर्वत्र सर्वैरपि आचार्यैः सम्मन्यते, समादृतम् अस्ति इति वक्तुं शक्यते। एतस्य लक्षणस्य खण्डनम् आचार्य विश्वनाथेन महता यत्नेन कृतः, तत्र खण्डनं कृतं वर्तते इति साहित्यदर्पणे प्राप्यते। आचार्य विश्वनाथस्य लक्षणं तु वाक्यं रसात्मकं काव्यम्। एतद् लघु सार्वद्विश्वतोमुखमिति वर्तते। अवश्यमेव सर्वैरपि एतदपि लक्षणं ग्राह्यमस्ति। पण्डितराजजगन्नाथस्य रमणीयार्थप्रतिपादकः शब्दः काव्यम् इत्यपि लक्षणं काव्यजगति साहित्यशास्त्रजगति ख्यातिं लभते। मान्याः एते तु अस्माकम् आचार्याः, पुरातनः आचार्याः, यथा श्रूयते पण्डितराजान्तं संस्कृतम्। अनन्तरमपि अनेके नवीनाः आचार्याः अपि काव्यलक्षणं लिखितवन्तः सन्ति। तेषां सर्वेषां तु अभिज्ञानं नास्ति, किन्तु येषां विषये अहं जानामि तेषामेव काव्यलक्षणानि अत्र वच्मि। काशीस्थाः श्रद्धेयाः कवयः आचार्य शिवजी उपाध्याय महोदयाः सरलं सरसं सुमधुरं सुस्पष्टं काव्यलक्षणं वदन्ति। निर्गलद्रसनिर्व्यूढं गुणालङ्कारसञ्चितं निर्दुष्टं भावभूयिष्ठं काव्यसाहित्यमेव तत्। अत्यन्तमेव रमणीयम् एतद् लक्षणं मन्तुं शक्यते। अस्माकम् आचार्याः कवयः श्रीमन्तः राधावल्लभत्रिपाठी महोदयाः अपि लोकानुकीर्तनं काव्यमिति प्रतिपादितवन्तः सन्ति। एतद्धि लक्षणम् अस्माकं साहित्यसमाजे काव्यजगति च सर्वैरपि समाद्रियते, श्रूयते। अनेकैः आचार्यैः समीक्षणमपि कृतं वर्तते। तत् सर्वमपि अस्माभिः अनुसन्धेयं दर्शनीयं च वर्तते। अनन्तरं सन्ति अस्माकम् आचार्याः समीक्षाचणाः प्रोफेसर् रहस्बिहारी द्विवेदी महोदयाः। एतेषां तु मन्तव्यमस्ति यत् वाग् एव काव्यं। यथा महाकविना कालिदासेन वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति उक्तं वर्तते। तद्वदेव एतेषां मन्तव्यमस्ति यत् सुहृदां हृदयाह्लादे लोकोद्बोधे च संगता प्रज्ञावतः कवे सद्वाक् काव्यमित्यभिधीयते। प्रज्ञावतः कवेः सद्वाक् काव्यमित्यभिधीयते। सुहृदः। अनन्तरम् अस्माकं महाकवयः प्रोफेसर् अभिराज राजेन्द्र मिश्र महोदयाः अभिराज यशोभूषणे विलिखन्ति। अत्यन्तमेव एतेषां लक्षणम् अस्माभिः अनुसन्धेयमस्ति। एते वदन्ति यत् काव्यं लोकोत्तराख्यानम्। एतेषां लक्षणमस्ति काव्यं लोकोत्तराख्यानं रसगर्भं स्वभावजं परत्रेह च निर्व्याजं यशोवाप्तिप्रयोजनम्। मान्याः अनेकेषामपि आचार्याणाम् इदानीं लक्षणानि अवशिष्यन्ते। तानि सर्वाणि अत्र वक्तुं नैव शक्यन्ते समयाभावात्। किन्तु एतद् वक्तव्यम् अस्माभिः अवश्यमेव अवधार्यं यत् सर्वेषाम् आचार्याणां यानि काव्यलक्षणानि तेषु तत्र विरोधः न वर्तते। तैः सर्वैरपि काव्यस्य एकमेकम् अङ्गं प्रस्तुतं वर्तते। यथा
एकेन दृष्टान्तेन अहं संगतिम् उपकल्पयामि। एकः नृपः स्वराजकुमारस्य कृते राजकुमारीम् अन्वेष्टुम् अनेकान् जनान् विज्ञान अप्रेषयत्। प्रेषितवान् इति। ते सर्वेपि गतवन्तः। युवतीं दृष्ट्वा आगताः तं नृपम् उक्तवन्तः पृथक् पृथक् वाक्येन। एकः कश्चित् वदति यत् हे राजन्, सा राजकुमारी काञ्चीसाट्याम् अतीव शोभते, सुन्दरी वर्तते। अपरः, भगवन्, यादृशानि आभूषणानि तया धृतानि तादृशानि तु मया दृष्टान्येव नैव, दुर्लभानि संसारे। तृतीयः, अहः अमृतवर्षिणी वागस्याः वर्तते। चतुर्थः, राजन्, कुलशीलसमुदाचारवती सेयं मधुरपदनिधानेनैव मनोहरदिति। पंचमः प्राह, महाराज, अनिर्वर्णनीया रूपशीलराजोचितविद्यादिवर्णने। षष्ठः, श्रीमन् अस्मत्कुमारानुरूपं सर्वथा राजकुमारी वर्तत इति। सप्तमः, असौ रूपे कन्दर्पललनेह, ज्ञाने भारतीव, किंच वैभवे श्रीसमाना, दृष्टमात्रेण मनः अस्माकं हरते। सर्वैरपि येभिः यथा यथा युवत्याः सुन्दर्याः वर्णनं कृतं वर्तते, किं कश्चिदस्ति विरोधः? नैव। यैः यादृशं दृष्टं तैः तादृशमेव तत्र प्रतिपादितमस्ति। अनेनैव प्रकारेण अस्माकम् आचार्याः अपि येषां यत्र दृष्टिः गता तदेव काव्यस्य स्वरूपलक्षणं तैः निर्धारितमस्ति। अतः अस्माभिः एतत् कदापि न वक्तव्यं यत् एकस्य आचार्यस्य लक्षणमेव साधु अपरस्य असाधु इति। एवमेव उक्त्वा अहं सर्वान् आचार्यान् प्रणम्य विरमामि। उत्तराखण्ड संस्कृत अकादमी संयोजकान् अहं प्रार्थये यत् भवद्भिः अयम् अवसरः प्रदत्तः। नमो नमः। अमरवाणी विजयताम्।